हरि ओम्। नमो नमः सर्वेभ्यो। आवास्मि दीपांशुः बोला। अद्य अहं भवतां समेषां समक्षे एकस्मिन् विषये चर्चां करोमि, यस्य शीर्षकः अस्ति मध्याङ्कयोः तात्पर्यम् एवं विशेषताः च। अर्थात् किम् अस्ति मध्याङ्कयोः तात्पर्यं तथा च तस्य विशेषताः किमस्ति, एतस्मिन् विषये अहं भवतां समक्षे चर्चां करोमि। सर्वप्रथमं मध्याङ्कः किम् अस्ति? अस्य आङ्ग्लभाषायां नाम अस्ति मेडिन्। अर्थात् मध्याङ्कः कश्चित् पदशृङ्खलायाम् एकः बिन्दुः भवति। अर्थात् एका शृङ्खला अस्ति 15, 16, 17, 18, 19, 20। येषाम् एकः मध्यबिन्दुः वर्तते मध्याङ्कः। अस्य कार्यं किमस्ति? अस्य कार्यमस्ति यत् द्वयोः भागेषु यः विभाजितं करोति, अर्थात् संख्याशृङ्खलायां द्वयोः भागयोः समानरूपेण विभाजितं करोति। मध्याङ्कस्य आदौ ये सङ्ख्याः भवन्ति तेषां मूल्यं मध्याङ्कात् लघुतमं भवति। अर्थात् मध्याङ्कस्य यः बिन्दुः भवति, अस्य अधः ये सङ्ख्याः भवन्ति तथा च उपरि ये सङ्ख्याः भवन्ति तेषां मूल्यं समानरूपेण भवति। मध्याङ्कात् अनन्तरं ये सङ्ख्याः भवन्ति तेषां मूल्यम् अधिकं वर्तते, अर्थात् तेषां मूल्यम् अधिकतमं वर्तते इति। अथ च अस्ति शिक्षामनोविज्ञाने मध्याङ्कः अर्थात् मेडिन् कश्चित् डेटा सेट् अस्मिन् मध्यमानः वर्तते। अर्थात् शिक्षामनोविज्ञाने मध्याङ्कः एकः डेटा सेट् भवति, यस्य गणना आङ्किकशृङ्खलायाः रूपेण केन्द्रीयप्रवृत्तीनां क्रियते इति मध्याङ्कः अस्ति। अस्य मध्याङ्कस्य अपर नाम किमस्ति? स्थानीयमापः। अर्थात् अस्य अपर नाम अस्ति स्थानीयमापः, केन्द्रीयप्रवृत्तेः स्थानीयमापः इति। अग्रे चलामः। अथ च अस्ति क्रमबद्धसङ्ख्यकशृङ्खलायां मध्यबिन्दोः स्थितिः तादृशी भवति यत् तस्य बिन्दोः उपरि अधः च चल अङ्कानां संख्या समानरूपेण भवति। अर्थात् एका संख्याशृङ्खला अस्ति, तस्य मध्यबिन्दोः स्थितिः अनेन प्रकारेण भवति यत् तस्य बिन्दोः उपरि तथा च अन्यतमम् अङ्कानां संख्या समानरूपेण भवति। अर्थात् कदापि संख्याशृङ्खला मध्याङ्कमाध्यमेन द्वयोः भागयोः विभाजितं भवति। अतः मध्याङ्कस्य निम्नलिखितशब्देषु परिभाषा क्रियते। किं? मध्याङ्कः कश्चित् आरोही अथवा अवरोही रूपेण व्यवस्थित आङ्किकशृङ्खलायाः एकं स्थानीयमूल्यम् अस्ति। अर्थात् संख्याशृङ्खलान् वयम् आरोहीरूपेण कुर्मः, अवरोहीरूपेण कुर्मः। आङ्किकशृङ्खलायाः एकं स्थानीयमूल्यम् अस्ति, यस्य उपरि अधः च आङ्किकशृङ्खलायाः अर्धाः अङ्काः वर्तन्ते। अर्थात् तस्य बिन्दोः अधः समान अङ्काः भवन्ति तथा च तस्य बिन्दोः अन्यतमं समान अङ्काः भवन्ति। मध्याङ्कः सः प्राप्ताङ्कः अस्ति, येन न्यूनतमं तथा च अधिकं प्राप्तकर्ता छात्राणां संख्या समानरूपेण भवति। अग्रे किमस्ति? मध्याङ्कस्य विषये केचन विद्वांसाः भवन्ति। ते विद्वांसाः अस्ति सर्वप्रथमं गैरेट् महोदयानुसारं यदा अव्यवस्थित अङ्कानाम् अथवा अन्य माप अर्थात् अव्यवस्थित अर्थात् यथा 5, 4, 3, 2, 1 अर्थात् ये संख्याः सन्ति
अन्यमापाः आकारमूल्यानाम् अनुसारं क्रमबद्धाः वर्तन्ते तेषां मध्याङ्कः अर्थात् मध्य अङ्कः मध्याङ्कः कथ्यते। एकम् उदाहरणमस्ति 1, 2, 3, 4। अत्र त्रीणि मध्यबिन्दुः अस्ति अर्थात् मध्याङ्कः अस्ति। अस्य उपरि तथा च अन्यतमम् अङ्काः 1, 2, 4, 5 समानरूपेण व्यवस्थितं सन्ति। गिल्फोर्ड् महोदयानुसारं मध्याङ्कः मापिन्याम् अनेन प्रकारेण परिभाषितं क्रियते किं यस्य उपरि अर्धाङ्काः अधः च अन्य अङ्काः विद्यमानाः वर्तन्ते। अर्थात् यस्य सङ्ख्याशृङ्खलायाम् उपरि अर्धा अङ्काः अर्धाङ्काः अधः च अन्य अङ्काः विद्यमानाः वर्तन्ते सः मध्याङ्कः इति कथ्यते। अथ च अस्ति मध्याङ्कयोः अर्थात् मध्याङ्कस्य द्वे भागे विभाजितं वयं कुर्मः किम् अव्यवस्थितमध्याङ्कः एवं व्यवस्थितमध्याङ्कः। सर्वप्रथमम् अव्यवस्थित आँकडानां मध्याङ्कः जानीमः। मध्याङ्कस्य गणना कर्तुम् आवश्यकम् अस्ति यत् अङ्कान् अवरोही आरोही अवरोही च रूपेण साधारणप्रबन्धस्य रूपे व्यवस्थितं कुर्यात्। अर्थात् एका सङ्ख्याशृङ्खला अस्ति एका सङ्ख्याशृङ्खला यथा किमस्ति 10, 11, 12, 13, 14, 15 इति येषाम् आरोही च अवरोहीरूपेण साधारणप्रबन्धस्य रूपे व्यवस्थितं कुर्यात्। अस्य स्पष्टीकरणं मध्याङ्कस्य परिभाषया माध्यमेन भवितुं शक्यते। किम् अव्यवस्थित अङ्कसामग्री अर्थात् अव्यवस्थित संख्यासामग्री अनेन मध्याङ्कः अस्य गणना कर्तुम् अधः लिखितसूत्रं कार्यं करोति। अर्थात् अव्यवस्थितमध्याङ्कस्य गणना एकं सूत्रेण माध्यमेन ज्ञातुं भवति। मध्याङ्कः अर्थात् यस्य अङ्ग्रेजीभाषायां नाम अस्ति MDM। सूत्रं किमस्ति n+1/2। यत्र n किमस्ति n अस्ति कुल प्राप्तानां संख्या भवति। एकम् उदाहरणेन माध्यमेन वयं ज्ञास्यामः। प्रश्नः अस्ति निम्नाङ्किते मध्याङ्कस्य गणना कुरु। अर्थात् संख्याः सन्ति 15, 8, 10, 9, 7, 11 एवं 13। उत्तरम् अस्ति सर्वप्रथमं किं क्रियते अङ्कान् व्यवस्थितं क्रियते। अर्थात् 7, 8, 9, 10, 11, 13, 15। प्रश्ने किं n बराबर 7 सूत्रे स्थापितं कृत्वा मध्याङ्कः किमस्ति मध्याङ्कस्य सूत्रमस्ति n+1/2। n+1/2 अस्य अनन्तरं संख्याः अनेन माध्यमेन वयं कर्तुं शक्नुवन्ति तत् 7+1/2 बराबर 4। अतः क्रमबद्ध अंकेषु यदा एते संख्याः अर्थात् 7, 7, 8, 9, 10 एषु संख्यासु गणनायां चतुर्थ स्थाने आयाति। अर्थात् 7, 8, 9, 10 अथवा कुत्रापितः गणनायां करणेपि अतः मध्याङ्कः अस्ति। किम् अस्ति मध्याङ्कः 10 इति मध्याङ्कः वयं प्राप्नोति। अथ अस्ति व्यवस्थित आँकडानां मध्याङ्कः अर्थात् मध्याङ्कस्य द्वे भागयोः विभाजितं भवति अव्यवस्थित तथा च व्यवस्थितम्। अथ च अस्ति व्यवस्थितम् आँकडानां मध्याङ्कः। अव्यवस्थित आँकडानां मध्याङ्कः किमस्ति यदा अङ्कसामग्री व्यवस्थितं भवति तदा मध्याङ्कः वितरणस्य 50% बिन्दुः भवति। अतः मध्याङ्कः ज्ञातुम् अङ्कानां
50% बिन्दुः ज्ञातुं कार्यं क्रियते। व्यवस्थितमध्याङ्कस्य गणना कर्तुं निम्नाङ्कितसूत्रं प्रयोगे वयं क्रियते किम् एन् एल् प्लस् वन् एन् अपॉन टू माइनस एफ् एफ् एम् इण्टु ऐ। एषः सूत्रः अस्ति व्यवस्थित आंकडानां मध्याङ्कः ज्ञातुम्। एकम् उदाहरणमस्ति। अच्छा, अथ सूत्रे एल् किमस्ति? एल् अस्ति असौ वर्गान्तरस्य वास्तविक निम्नतम सीमा यस्मिन् एन् अपॉन टू आयाति। एन् किमस्ति? एन् अस्मिन् एन् कुल आवृत्तीनाम् एन् एन् अपॉन टू किमस्ति कुल आवृत्तीनाम् अर्धः। तथा च एफ् किमस्ति? एन् अपॉन टू वर्गान्तर अधः तस्य वर्गान्तरस्य सञ्चयी आवृत्तयः। एफ् एम् अस्ति एन् अपॉन टू वर्गान्तरस्य आवृत्तयः। तथा च ऐ किमस्ति? वर्गान्तरस्य आकारः अस्ति। एकम् उदाहरणमस्ति। निम्नाङ्किते मध्याङ्कस्य गणना कुरुत्। एषा संख्याशृङ्खला सन्ति। अत्र सूत्रं माध्यमेन संख्यां व्यवस्थितं क्रियते। अत्र n अपॉन टू बराबर 25 अपॉन टू, अत्र l इयम् अस्ति, f अस्ति, i अस्ति, fm अस्ति। सूत्रे कृत्वा तदा किमस्ति? मध्याङ्कः षड्विंशतिः प्राप्नोति वयम्। अथ च अस्ति मध्याङ्कस्य विशेषताः। मध्याङ्कस्य विशेषताः किं सन्ति? सर्वप्रथमम् अस्ति केन्द्रस्योपरि निर्देशः। अर्थात् मध्याङ्कस्य एका विशेषता किमस्ति यत् एषः केन्द्रं प्रति निर्दिशति। अर्थात् के संख्याशृङ्खला सन्ति यथा 1 2 3 4 5 6 7 8 9 10। तो अस्मिन् संख्याशृङ्खलायां मध्याङ्कः केन्द्रस्योपरि निर्देशं करोति। अतः एषः केन्द्रीयप्रवृत्तेः मापः कथ्यते। द्वितीयमस्ति वितरणस्य मध्यबिन्दोः निर्दिशति। अर्थात् मध्याङ्कस्य विशेषता अस्ति यत् एषः वितरणस्य अमुं बिन्दुं सूचयति यस्य उपरि किमस्ति? अधः च समान प्राप्ताङ्काः वर्तन्ते। पूर्वे वयं पठामः किं संख्याशृङ्खलायां मध्याङ्कः किमस्ति। अग्रे चलामः। अथ च अस्ति मध्याङ्कस्य उपयोगाः। मध्याङ्कस्य उपयोगाः किं सन्ति? सर्वप्रथमं वास्तविकमध्यबिन्दोः निर्धारणम्। अर्थात् मध्याङ्कस्य उपयोगिता अस्ति कि अनेन कश्चित् वितरणस्य वास्तविकमध्यबिन्दोः निर्धारणं सम्भवः भवति। द्वितीयमस्ति वितरणस्य केन्द्रीयप्रवृत्तेः निर्धारणं। केन्द्रीयप्रवृत्तेः अर्थात् मध्य अंक केषाञ्चन संख्याशृङ्खलायां कस्मिंश्चित् संख्याशृङ्खलायां मध्यबिन्दुः केन्द्रीयप्रवृत्ते कथ्यते। मध्याङ्कः वितरणस्य केन्द्रीयप्रवृत्तिं निर्धारितकरणस्य उपयोगी यन्त्रम् अस्ति। तृतीयमस्ति मध्याङ्कमाध्यमेन वयं ज्ञातुं शक्यन्ते यत् प्राप्ताङ्कः केन्द्रीयप्रवृत्तिं प्रभावितं करोति तस्य स्थाने किमस्ति। निष्कर्षरूपेण वयं कथयितुं शक्यन्ते सर्वप्रथमं सन्तुलितप्रतिनिधित्वम्। अर्थात् मध्याङ्कः अमुं मानं दर्शयति यत् दत्तांशानाम् अर्थात् कश्चित् संख्याशृङ्खलायां द्वयोः समानभागयोः विभाजितं करोति। अर्थात् अर्धाः मानाः अनेन न्यूनतमाः समानाः वा भवन्ति, अर्धा च अनेन अधिकाः समानाः वा भवन्ति इति। द्वितीयमस्ति चरममानैः अप्रभावितम्। अर्थात् एषः अत्यधिकं लघुदीर्घ वा मानैः प्रभावितं न वर्तते। अर्थात् संख्याशृङ्खलाः कदापि
दीर्घतमा भवति दीर्घतमा भवति तथापि अत्यधिकं लघुदीर्घमानवे एषः प्रभावितं न वर्तते। अतः यदा दत्तांशेषु अर्थात् आकराणां विषमता भवति तदा एषः औसततुलनायाम् अधिकम् उपयुक्तं भवति इति। अद्य वयं पद्याङ्कयोः तात्पर्यं विशेषता च विषये ज्ञास्यामः इति। धन्यवादः।